एकां कथां स्मरामि। बाल्ये क्वचित् पठिता अस्ति इयं कथा। तत्र कस्मिंश्चित् ग्रामे कश्चन आसीत्। सः कुत्रापि गत्वा अध्ययनं कृत्वा आगतः, स्वीयग्रामं प्रति आगतः। तस्मिन् ग्रामे अन्येन केनापि अध्ययनं न कृतं। स्वग्रामं प्रति सः आगतः। तदागमनकाले तत्रत्याः सर्वेपि ग्रामीणाः जनाः तम् अपृच्छन्, त्वया अन्यत्र गत्वा अध्ययनं कृतमस्ति खलु, किम् अधीतम् इति। तदानीं तेन उक्तं, मया गजकर्णकान्तम् अध्ययनं कृतम् इत्युक्तं। तादृशः ग्रन्थः, तादृशी विद्या वा एतैः कुत्रापि न श्रुता। गजकर्णकान्तम् अध्ययनं कृतम्, अयं शब्दः एव अत्यन्तं गम्भीरः वर्तते। गजकर्णकान्तम् अनेन अध्ययनं कृतं, तेन अयं महान् पण्डितः जातः। अस्माकं ग्रामीणः महान् पण्डितो जातः, अन्यत्र गत्वा अध्ययनं कृत्वा महान् पण्डितो जातः इति ते सर्वेपि नितरां सन्तुष्टाः जाताः। तदनन्तरं तस्य सम्माननादिकं कृतं। तदर्थं व्यवस्था सर्वापि कृता अस्ति। तद्वासार्थं व्यवस्था सर्वापि कृता वर्तते। सर्वत्र एते प्रचारम् अकुर्वन्। अस्मद्ग्रामे गजकर्णकान्त अध्यायी अस्ति कश्चन इति सर्वत्र प्रचारमपि अकुर्वन्। तेन तस्य स्वग्रामे स्वस्थाने महान् भोगोऽपि तेन प्राप्तः अस्ति, प्राप्यमाणः आसीत्। कस्मिंश्चित् दिवसे अस्मिन् ग्रामे कश्चन महान् विद्वान् अस्ति। तेन तद्ग्रामीणैः सर्वैरपि तस्य सम्माननं क्रियमाणमस्ति। तर्हि एतद् ग्रामवासिनः सर्वेपि जनाः तत्र विदुषां सम्यक्तया सम्माननं कुर्वन्ति इति ज्ञात्वा कश्चन विद्वान् सः तं ग्रामं प्रति आगतः। अनेन शास्त्राणि अधीतानि, न्यायादिशास्त्राणि अधीतानि। सः तं ग्रामं प्रति आगतः। आगत्य तद्ग्रामस्थान् अप्राक्षीत्, मम अस्मिन् ग्रामे सम्माननं किमपि धनं दीयतां, मया शास्त्राण्यधीतानि, तदर्थं मम किमपि धनं दीयताम् इति तेन पृष्टं। तदानीं तत्रत्याः सर्वेपि ग्रामीणाः अवोचन्, त्वं विद्वान् असि वा? आम्, अहं विद्वान् अस्मि, परन्तु त्वं विद्वान् असि वा न वा इति अस्माभिः परीक्षा कर्तव्या अस्ति इति तत्रत्यैः उक्तं। कथं क्रियते परीक्षा? अस्मद्ग्रामे कश्चन विद्वान् अस्ति, तेन सह भवतः शास्त्रार्थचर्चा कर्तव्या, तदानीं भवन्तः विद्वांसः सन्ति इति वयं मन्यामहे इत्युक्तं। भवतु, यतोहि अस्य निकटे किमपि नास्ति, अतः अवश्यं शास्त्रार्थः कर्तव्यः, तेन किमपि लभ्येत इति मत्वा भवतु अवश्यं करिष्यामि इत्यवोचन्। एते सर्वेपि तस्य सकाशम् अगच्छन् अवोचन्, कश्चन आगतः अस्ति, देशान्तरात् कश्चन आगतः अस्ति, सः आत्मानं विद्वांसं वदति, अतः तेन सह परन्तु सः विद्वान् अस्ति वा न वा इति अस्माभिः ज्ञातव्यमस्ति। तदर्थं भवद्भिः साकं तस्य शास्त्रचर्चा भवतु। यदि भवद्भिः अनुमोदनं क्रियते तर्हि सः विद्वान् इति वयं मन्यामहे इति ते अवोचन्। तदानीम् अनेन उक्तं, भवतु तत्सर्वं मास्तु, तस्य सम्माननं कृत्वा प्रेष्यताम् इति अनेन उक्तं। किमर्थमेव उच्यते, भवद्भिः गजकर्णकान्तम् अध्ययनं कृतम्, अतः तेन सह शास्त्रार्थचर्चा भवतु इत्युक्तं। भोः, तत्सर्वं मास्तु, मया उच्यते एवं भवतु, तस्य सम्माननं कृत्वा प्रेषयन्तु। कुतः एतादृश शास्त्रचर्चादिकं कुतः? तस्य सम्माननं कृत्वा प्रेषयन्तु इत्यवोचत्। न तत्सर्वं न भवतु, शास्त्रचर्चा कर्तव्यैव इति ग्रामीणाः सर्वेपि अवोचन्। तर्हि भवतु इति सः आगतः। द्वावपि उपविष्टौ, सर्वेपि जनाः उपविष्टाः सन्ति। इदानीं शास्त्रचर्चा भवतु। अनेन पृष्टम्, अनेन विदुषा पृष्टौ, सः ग्रामस्थः पृष्टः, भवद्भिः किम् अधीतं? भवद्भिः साकं मया शास्त्रचर्चा क्रियते चेदेव सम्माननं क्रियते इति अत्रत्यैः उक्तम्, अतः शास्त्रचर्चां करिष्यामः। परन्तु भवद्भिः किम् अधीतं? मया तु न्यायः, व्याकरणं, वेदान्तः, मीमांसा एतानि शास्त्राणि अधीतानि, अतः भवद्भिः किम् अधीतं? तेन उच्यते, मया गजकर्णकान्तम् अध्ययनं कृतम् इति पुनः तेन उक्तम्। तन्नाम अनेन पूर्वं नैव श्रुतं। मया व्याकरणमधीतं, न्यायशास्त्रमधीतं, वेदान्तशास्त्रमधीतं, सर्वाण्यपि शास्त्राणि अधीतं, परन्तु गजकर्णकान्तम् अध्ययनं तु मया न कृतम् इति अस्यापि भीतिः सञ्जाता। गजकर्णकान्तविद्या सा का विद्या? सा मया इयं विद्यैव न श्रुता इति अस्यापि भीतिः सञ्जाता। भवतु, तथापि चर्चा भवतु इति आरभ्यतां। तेन उक्तं, भवता एव आरम्भः भवतु इति तेन अनेन उक्तं। भवतु, तर्हि प्रथमतः मीमांसाशास्त्रे
चर्चा भवतु वा इति अनेन विदुषा पृष्टमस्ति। तदानीं तेन किञ्चित् विचिन्त्य उक्तं, भोः तत्र मांसादेहविषये चर्चा मास्तु, अहं मांसं न खादामि, तन्मह्यं न रोचते, तत् खादनमेव यदा मया न क्रियते तद्विषये चर्चा कुतः, इयं चर्चा मास्तु इति उक्तं। तदानीं सर्वमपि अनेन अवगतमस्ति। एतावान् अवकाशः लभ्यते चेत् विदुषा सम्यक् ज्ञायते खलु, एतादृशः अवकाशः अनेन लब्धः ज्ञातुम्, इदं रन्ध्रं लब्धमस्ति तेन। ओ तर्हि अत्रत्यः एतत् ग्रामस्य स्थितिः सर्वापि अनेन विदुषा क्षणेन समधिगता अस्ति। ओ तर्हि अनेन, परन्तु अनेन उच्यते गजकर्णकान्तम् अध्ययनं कृतं, गजकर्णकान्तम् अध्ययनं कृतम् इति तु उच्यते, इदं तु नाम मया कदापि न श्रुतं। तर्हि का सा विद्या? तर्हि तेन उक्तं, भवतु मीमांसाशास्त्रे मास्तु, भवद्भिः गजकर्णकान्तम् अधीतम् इत्युच्यते खलु, तद्विषये चर्चा भवतु इत्युक्तं। तदानीम् अनेन किञ्चित् निकटे आगत्य तस्य कर्णे उक्तं, गजकर्णकान्तम् अध्ययनम् इत्युक्ते अन्यत् किमपि नास्ति, सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः इति तावत्पर्यन्तं मया इमानि नामानि गणपते महागणपतेः एतादृशानि नामानि मया अधीतानि, तावत्पर्यन्तं मया अध्ययनं कर्तुम् अन्यत्र गतमस्ति। तत्र तेः गजकर्णकः सुमुखश्च एकदन्तश्च कपिलो गजकर्णकः तावत्पर्यन्तम् उपदिष्टमस्ति, एतावदेव अहं जानामि इति सः अवोचत्। तदानीम् अनेन किं कृतम् इत्युक्ते, भवतु इत्युक्त्वा अनुपदमेव तत्र देशान्तरात् आगतः अयं विद्वान् किम् अकरोत् इत्युक्ते द्रुतमेव उत्थाय तस्य पादात् एकं केशम् उत्पाट्य स्वीयकर्णे निधाय ततः प्रस्थितः। तत्रत्यः ग्रामीणाः सर्वेपि पश्यन्तः आसन्, किं जायमानमस्ति अत्र, शास्त्रचर्चा नैव कृता, किमपि द्वाभ्यामपि मिथः किमपि भाषितमस्ति, रहः किमपि द्वाभ्यां भाषितमस्ति, अयं तु उत्थाय तस्य पादात् केशमेकम् उत्पाट्य कर्णे निधाय गच्छन् अस्ति, किं जायमानमस्ति अत्र इति नैव अवगतमस्ति एतैः ग्रामीणैः। तदा एते सर्वेपि तस्य पृष्ठतः गत्वा तं देशान्तरादागतं विद्वांसं गृहीत्वा प्राक्षु, किं क्रियते भवद्भिः, शास्त्रचर्चैव न कृता, भवतां सम्माननं नापेक्षितं वा? तदानीं तेन उक्तं, न भवतां ग्रामे यः अस्ति सः सर्वासु विद्यासु निपुणः अस्ति, तस्य केशमात्रेण केशम् उत्पाट्य तस्य केशस्य मम कर्णे निधानमात्रेण मया सर्वाः अपि विद्याः लब्धाः, अतः एतावदेव अलं, मम अन्यत् किमपि मास्तु इति अवोचन्। तदानीं ते सर्वेपि तत्रत्याः ग्रामीणाः सर्वेपि, ओ एवं वा, तस्य पादे विद्यमानेषु केशेषु एतादृशं वैशिष्ट्यम् अस्ति वा, तर्हि वयं सर्वेपि तत् कर्णे धारयामः, तं केशं कर्णे धारयामः इति ते सर्वेपि गत्वा तस्य पादं गृहीत्वा सर्वेपि केशान् उत्पाटयन्तः आसन्, उत्पाटयितुम् आरब्धाः आसन्। तदानीं तेन उक्तं, भोः इयं हिंसा मम मास्तु, नाहं विद्वान्, अयमेव विद्वान् अस्ति, यद्यद् मम कृते कृतमस्ति तत्सर्वमपि अस्य कृते भवतु, अयमेव वस्तुतः अयमेव विद्वान् अस्ति, अतः अस्य सम्माननं महता वैभवेन अस्य सम्माननं भवतु, अहं केवलं तस्य शिष्यो भूत्वा तस्य परिचारकः भूत्वा तस्य पृष्ठे तिष्ठामि इति अनेन उक्तम्। इति एका कथा उक्ता अस्ति। परन्तु एतादृशीं कथाम् उक्त्वा अन्ते किम् उपदिष्टमस्ति इत्युक्ते, विद्या अवश्यं तत्र दृढा अस्माभिः सम्पादनीया, आपातज्ञानेन वा प्रतारणादिना वा नैव किमपि साधयितुम् अस्माभिः शक्यते, अवश्यं ज्ञानम् अस्माभिरवाप्तव्यम् इति अस्याः कथायाः नीतिः वर्तते इति उपदिष्टमस्ति। अतः एतत्